स व लक्षण व्यवसायो व्यवस्थानसंस्थानस्थानतोपरमस्पष्टस्तुष्टस्पुष्टसुभेक्षणः रामो विरामो विरजो मार्गो नियो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगरभशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्राणम् अर्थो ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विणस्तविष्टो भूधर्मयूपो महामघः नक्षत्रनेमि हनः यज्ञयित्यो इत्यो महीत्यच्च कृतस्सत्रं सता गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतस्वमुखः सूक्ष्म सुघोषः सुखदस हृत वीरबाहुरविदारणः स्वापनस्वशोऽव्यपीनैकात्मा नैककर्मकृत वत्सरोवत्सरो वत्सीरत्नगरभोवनेश्वकृद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञातसहस्रांशुर्विधत कृतलक्षणः गभस्तिनेमिस्सत्त्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतरगोक्ताज्ञानगम्यः पुरातनः शरीरीभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोम पुंमृतपः सोमः पुरुजिः पुरुसत्तमः विनयो जयः सत्यसन्धो दाशारहः सात्वतां पशिः जीवो विनयितः साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदृषयोऽन्तकः अजो महार्हस्वभाव्योजितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातृविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशङ्गः कृतान्तकृ रुणो द्रविणः प्रदः दिवस्पृक् सर्वदृभ्य सो वधस्पतिरयोनिदः भिषक सामकृत्सामनिर्वाणं भीषजम्भिषक संन्यासकृत्थमशान्तो निष्ठा शान्त्यः परायणं शुभाङ्गशान्तिरः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनिवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्स वत्स श्रीवासश्रीपतिः श्रीमताम्बरः श्रीदश्रीश्रीनिवास श्रीनिधिश्रीविभवनः श्रीधर श्रीकरश्रेयश्रीमल्लोकत्रयाश्रयः स्वक्षस्सङ्गशतानन्दोऽनन्दृतोगणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतश्च क्षुरनेशतः स्थिरः भूषयो भूषणो भूतिर्शोकशोकनाशन अर्चिष्मार्चि कुकंभ विशुद्धात्माशोधन अनुद्धों प्रतिरत प्रद्युमित्रम काल ने वीरशोरीशनेश्वर लोकाश केशवव केशिहरी कामदेवः कामपालः कामीकान्तकृतगमः अनिर्देशव पुरुविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजमहोरगः महाकृतरमहायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेत वसुप्रदः वसुप्रदो वासुदेवो वसुरु सद्गतिः सत्कृतिस्सत्तासत्पूतिस्सत्परायणः शूरसेनो यदि श्रेष्ठस्सन्निवसुस्वीय पुनः भूत वासो वासुदेवः नलः दर्पः दर्पतो धृप्तो धृधरोधपराजितः विश्वमूर्तिरमहामूर्तिर्दीप्तमूर्तिरमूर्तिमान् व्यक्तशतमूर्तिशताननः एको नैकसवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गोवराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृतः शीरचलश्चलः अमानीमानतो मान्यो लोकस्वामी त्रिलोकधृक सुमेधमेधजोधिन्यः सत्यमेधा तेजोदृषोऽतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो विग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्दयो दुरदिक्रमः दुरारिः दुर दुर दुरा दुरा शुभाङ्गो लोकसारङ्गस्तु महाक मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्ननाभः सुलोथनः शीतैरीयी सुवर्णबिन्दुरक्षोभिः सर्ववागीश्वरेश्वरः योगी, गीशः सर्वकामदः आश्रमश्रमणक्षामः पर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितमः दमा अपराजितः सर्वसहो नियन्तानियमो यमः सद्वधातिकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हप्रियकृत्प्रीतिवर्धनः विहाय स गतिर्जोतस्सुरुचिर्हुतविभुः तविर्विरोचनः सूर्यः सवितरविलोचनः अनन्तो हुतभुग्भोक्ता सुगतो नैकतो क्लदः अनिर्विण्णः सदा मर्षि सनातनातनतमः कपिलः कपिलौ व्ययः स्वस्ति दस्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशरो दक्षो वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः मुत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो विदिशो व्यादिशो दिशः अनादरभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादर भीमो भीमपराक्रमः आधारणिलयो पुष्पः सप्रजागरः ऊर्ध्वगः सत्पताचारः प्राणदः पणवःपणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविरेकात्मजन्मृत्युजरादिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतयज्ज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञ यज्ञभुयज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्ना दैव च आत्मयो दातो वैखानः देवकी नन्दनस्रष्टाश्रुतीशः पापनाशनः शङ्कभृन्नन्दकी रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गधीशाङ्गी शङ्कीचक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली चक्री च नन्दकी श्रीमान्नारा विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गधीशाङ्गीशङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गधीशाङ्गीशङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमयति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम श्रीराम राम रामेतिरमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामीति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम अवरानने ॐ नमैति अच्युतानन्तगोविन्दनामोच्चारणभेष नश्यन्ति सकलारोगसत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 गोविन्दाय नमः अच्युताय नमः अनन्ताय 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 नमः கோவிந்தய நம அச்சுய நம அனந்தய நமவிந்தய நம அச்சு நம அனந்தய நமவிந்தய நம அச்சு நம அனந்தய நமவிந்தய நம அச்சுய நம அனந்தய நமவிந்தய நம அச்சுய நம அனந்தய கோவிந்தாய ந Achyuta yanamaha, namaha yanamaha, namaha Govinda yanamaha, namaha Achyuta namaha Ananta yanamaha, namaha Govinda namaha Achyuta namaha Ananta yanamaha, namaha Govinda ya namaha Ananta yanamaha, namaha Govinda Hcota yanamaha, Ananta yanamaha, maham, yanamaha, yana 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 yanamaha, Ananta yanamaha, maham, yanamaha. अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः अनन्ताय नमः गोविन्द अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन् गोविन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अन्ताय नमः da uta utaanta guda gu uta anta अनन्ताय नमः अच्युत् अुताय नमः अनन्ताय नमः गोविन्दय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय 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 नमः अच्युताय नमः अच्युताय नमःन् ய நம அனன்ய நமவிய நம அச்சுத்தய நம அனன்ய நமவிய நமவிய நம அச்சு நம அனன்ய நோவிய நம அச்சுத்தய நம அனன்ய ந गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः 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 गोविन्दाय नमः अच्युतानन्त गोविन्दनामोच्चारणभेषदरोगान्मे नाशय शेषानाश धन्वन्तरे हरे दुर्वारदेवारिनिकायकालं संसारसिन्धोरपरञ्च कूलम् कृष्णाप्रदत्ताक्षयसिन्धुकूलम् भवार्णवस्योत्तरणानुकूलम् तमालनीलं धृतहेममालं विश्वस्य मूलं विविधोरुलीलं भैष्मीविरोलं भुवने कपालं भक्तालबालं प्रणमामिबालम्

पेदेनो तृप्तिम्बत भगवतः पश्यत कृपां नमामि कृष्णं प्रविलुप्तृष्णं स्मरामि सदा देवं सदानिदेवं दुर्तो दयाभिरामं दयितं निकामं पञ्चवे विश्वेशतीर्थयतिना नारचितं पद्यपञ्चकम् तपःस्वाध्यायशुश्रूषा कृष्णपूजारतं मुनिं विश्वेश्वमिष्टन्दे परिव्राट् चक्रवर्तिनं श्रीकृष्णार्पणमस्तु